ॐ श्रौत्रार्हन्ति जनिर्गुण्यैर्महर्षिभिरहरदिवन्तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र उत्तरकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 9मः पाठः गतपाठः प्रवृत्तः। तत्र सर्वादौ अस्माभिः सूत्रं पठितं नित्यं पणः परिमाणे इति। परिमाणार्थे गम्यमाने पणधातोः नित्यम् अप् इति प्रत्ययः भवतीति अर्थः दृष्टः। भावे कर्तरिचकारके इत्यादि अर्थगतसम्बन्धः अपि एषु सूत्रेषु वर्तते। यानि सूत्राणि पठ्यमानानि सन्ति अस्माभिः अद्यत्वे तत्र मूलकपणः शाकपणः इति उदाहरणद्वयं पठितं। ततः व्यवहारार्थं मूलकादीनां परिमितो मुष्टिर्बध्यते सः अस्य विषयः इत्युक्तं। ततः परिमाणे किम् इत्युक्तं पाणः इति अग्रिमं नाम प्रत्युदाहरणं तत्र दृष्टम्। ततः तत्र अग्रिमं सूत्रं पठितम् अस्माभिः मदोनुपसर्गे इति। तत्र उपसर्गरहितात् मद् इति धातोः अपप्रत्ययः भवति इति अर्थः पठितः। धनमदः इति उदाहरणं साधितम्। उपसर्गे तु उन्मादः इति भवति इति तत्र दृष्टम्। ततः प्रमदसम्मदौ हर्षे इति अग्रिमं सूत्रं पठितं। तत्र अनयोः द्वयोः निपातनम् अप्रत्ययान्ततया क्रियते। तत्र हर्षार्थः यदि न भवति तदा तु प्रमादः सम्मादः इति तत्र उदाहरणं भवति। ततः तत्र समुदोरजः पशुषु इति अग्रिमं सूत्रमस्माभिः पठितं। तत्र सम्पूर्वः अजिः समुदाये उत्पूर्वश्च प्रेरणे तस्मात् पशुविषयकात् अप्स्यात् इति अर्थः पठितः। आघञपोः इत्युक्तेः विभावः न अजेर्व्यघञपोः इत्यत्र। समयः पशूनां सङ्घः उदजः पशूनां प्रेरणं पशुषु किं समाजो ब्राह्मणानाम् उदाजः क्षत्रियाणाम् इमानि उदाहरणानि दृष्टानि। ततः अक्षेषु ग्लहः इति सूत्रेण ग्लह इति शब्दः निपातितः अप्रत्ययान्तः। तत्रोक्तम् अक्षशब्देन देवनं लक्ष्यते। तत्र यत् पाणरूपेण ग्राह्यं तत्र ग्लहः इति निपात्यते। अक्षस्य ग्लहः व्यात्यूक्षीम् अभिसरणग्लहाम् अदीव्यन् इति माघकाव्ये प्रयोगः अपि चर्चितः। अक्षेषु किं पादस्य ग्रहः अक्षार्थः यदि नास्ति तर्हि तु तत्र ग्रहः नाम लत्वं न भवति इति। तदनन्तरं प्रजनेयसर्तेः इति सूत्रम् अस्माभिः पठितं। तत्र प्रजनार्थे गम्यमाने सृधातोः अपप्रत्ययः भवति। प्रजनं प्रथमगर्भग्रहणम् इत्युक्तं गवाम् उपसरः। तर्हि तत्र पृष्टं कथम् अवसरः प्रसरः इति अधिकरणे पुंसिसंज्ञायाम् इति घञ् पुंसिसंज्ञायां घप्रायेण इत्यनेन घञ् प्रत्ययः तत्र अवगन्तव्यः इति उक्तं। ततः ह्वस्सम्प्रसारणञ्च न्यभ्युपविषु इति अग्रिमं सूत्रमस्माभिः पठितं। तत्र तदेव ह्वे इति धातोः सम्प्रसारणं भवति अप्रत्ययः भवति न्यभ्युपविषु इत्यादिषु उपसर्गेषु सत्सु। निहवः निहवः अभिहवः उपहवः निहवः विहवः इत्यादीनि रूपाणि दृष्टानि। एतद्भिन्नः यदि उपसर्गः तदा तु घञेव भवति। प्रफायः इति प्रत्युदाहरणत्वेन तत्र दृष्टम्। ततः आङ्युद्धे इति सूत्रं पठितं।
आङि उपपदे सति हुय इति धातोः अपप्रत्ययः भवति। आहूयन्ते अस्मिन्निति आहवः इति उदाहरणं पठितं। युद्धे किम् आह्वायः, युद्धार्थः यदि नास्ति तदा तु आह्वायः इत्येव भवति इति च पठितं। ततः निपानमाहावः इति अग्रिमं सूत्रं पठितम्। आङ् पूर्वस्य ह्वयतेः सम्प्रसारणम् अवृद्धिश्चोदकाधारः चेद्वाच्यः, नाम उदकाधारः यदि वक्तव्यः तदा आहावस्तु निपातनं स्यात् उपकूपजलाशये इति तत्र अर्थपरापङ्क्तिः अपि पठिता मूले। ततः हनश्च वधः इति सूत्रं पठितम्। अनुपसर्गाद्धन्तेर्भावे अप्स्यात् वधादेशश्चान्तोदात्तः इति सूत्रस्य अर्थः तत्र पठितः। वधेन दस्युम् इति अन्तोदात्तत्वेन उदाहरणं वेदस्य अत्र दर्शितम्, अथवा मन्त्रांशस्य उदाहरणं दर्शितं। ततः चाद् घञ् घातः, नाम घञ् अपि भवति, अतः घात इत्यपि रूपम् अत्र सिद्धं भवति इत्युक्तम्। ततः मूर्धौ घनः इति सूत्रम् अस्माभिः अग्रे पठितम्। तत्रोक्तं मूर्तिः काठिन्यं, तस्मिन् अभिधेये हन्तेरप्स्यात् घनश्चान्तादेशः, तत्र उदाहरणं च साधितम् अभ्रघनः। तदनन्तरं कथं सैन्धवघनमानय इति धर्मशब्देन धर्मी लक्ष्यते इति नाम प्रयोगः भवति, परन्तु धर्मद्वारा तत्र धर्मिणः अर्थः अवगम्यते इति भावः। तदनन्तरम् अन्तर्घनो देशे इति सूत्रं पठितम्। तत्रोक्तं वाहीकग्रामविशेषस्य संज्ञेयं का अन्तर्घनः इति, नाम निपात्यते। अन्तर्घनः इति पाठान्तरं, नाम अन्तर्घनो देशे इत्यपि क्वचित् पाठः दृश्यते, परन्तु अन्तर्घनो इति नकारयुक्तः पाठः एव अत्र ग्रन्थकर्त्रा आदृतः वर्तते। ततः अस्माभिः सूत्रं पठितुमारब्धम् अगारैकदेशे प्रघणः प्रघाणश्च इति। अस्य सूत्रस्य पदच्छेदः अत्र अनुवृत्तिविचारः च अस्माभिः गते पाठे कृतः। अस्य सूत्रस्य अर्थः तु इतोपि विस्तरेण द्रष्टव्यः वर्तते। इदं सूत्रमस्माभिः पठ्यमानं वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् अस्माभिः लक्षिताः। वधेन दस्युमिति ऋग्वेदस्थोऽयं मन्त्रः स्वरप्रदर्शनाय पठितः। घात इति हनस्तोचङ्नलोः इति तत्त्वं, चजोः इति कुत्वं, मूर्तौ घनः, अभ्रघन इति अभ्रस्य काठिन्यमित्यर्थः, भाव इत्यनुवृत्तेः कथमिति सैन्धवकाठिन्यस्य आनयनान्वयासम्भवादिति भावः समाधत्ते धर्मशब्देनेति। अन्तर्घनो देशे देशविशेषे वाच्ये अन्तरित्युपपदे हन्तेर्प्रकृतेर्घनादेशश्चेत्यर्थः। निपातनात् पूर्वपदात् संज्ञायामिति नत्वा भावः अगारैकदेशे इति। एतावत्पर्यन्तः व्याख्याभागः च अस्माभिः गते पाठे पठितः। अयम् अस्मत्क्रमे तत्र नवमः पाठः उत्तरकृदन्तप्रकरणस्यास्य प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे अत्र दशमः पाठः उत्तरकृदन्तप्रकरणस्यास्य आरब्धो भवति। तत्र व्याख्याता किं कथयन्नस्ति अग्रे इति पश्यामः। अगारैकदेशशब्देन अगारैकदेशविशेषः विवक्षितः खलु व्याख्यानात्। नाम वस्तुतः सूत्रस्य अर्थः अत्र आदौ सरलतया द्रष्टव्यः। किमुक्तं सूत्रं पश्यन्तु। अगारैकदेशे प्रघणः प्रघाणश्च, नाम अगारं नाम गृहविशेषः, गृहमित्येव।
तस्य एकदेशस्य विवक्षायां नाम एकदेशः यदि विवक्षितः भवति तदा प्रघणः इति शब्दः वा प्रघाणः इति वा शब्दः तत्र निपात्यते इति भावः। एवमस्ति नाम अच् प्रत्ययान्ततया प्रघणः इत्यपि निपात्यते, प्रघाणः इति घञ् प्रत्ययान्ततया अपि निपात्यते इति भावः। एवं खलु। व्याख्याता कथयति तदाह द्वारैकदेश इत्यादि। तदाह इत्यपि स्थूलाक्षरेषु परिगणितं दृश्यते तत्र। अतः नाम मम सविधे यत् पुस्तकं वर्तते अतः तदाह इति स्थूलाक्षरेषु न तद् कृशाक्षरेषु एव परिगणनीयं, यतः मूले तदाह इति शब्दः नास्ति। एवं खलु। मूले तु द्वारैकदेश इति एवम् आरम्भः कृतः। अस्तु भवतु नाम मूले पश्यामः। द्वारैकदशे इति जातम् अस्ति, तत्रापि दोषः वर्तते। अतः द्वारैकदेशे इति कर्तव्यं, तत्र दकारात् परतः एकारः योजनीयः। द्वारैकदेशे द्वौ प्रकोष्ठौ अलिन्दौ इत्यपि उच्यते। आभ्यन्तरो बाह्यश्च। सम्यक्। द्वारस्य एकस्मिन् देशे द्वौ प्रकोष्ठौ भवतः, एकः आभ्यन्तरः प्रकोष्ठः, अपरः बाह्यः प्रकोष्ठः। सम्यक्। तत्र बाह्ये प्रकोष्ठे निपातनादिदं, बाह्यः यः प्रकोष्ठः भवति तत्र निपातनात् इदं भवति। इदं शब्दस्वरूपद्वयं निपात्यते, प्रघणः प्रघाणः। एवं खलु। नाम द्वारस्य एकस्मिन् तत्र भागे क्वचित् प्रकोष्ठद्वयमस्ति, एकः अन्तः वर्तते, एकः बहिः वर्तते। तत्र बाह्यः यः वर्तते तस्मिन् अर्थे इदं निपात्यते। तत्र व्याख्याता कथयति प्रकोष्ठौ दीर्घचतुरसधिष्ण्यौ तौ आलिन्दनामानौ प्रवेशयोग्यौ इति। आलिन्दमित्यपि नाम उच्यते, प्रवेशयोग्यौ, तत्र प्रवेशः कर्तुं शक्यते, तादृशौ प्रकोष्ठौ एतत् पदवाच्यौ भवतः इति भावः इति व्याख्याता कथयन्नस्ति। मूले कथयति प्रविशद्भिः जनैः पादैः प्रकर्षेण हन्यते इति प्रघणः प्रघाणः। हन्यते नाम हननं नाम तत्र हिंसाविशेषः इति न, परन्तु पादैः तत्र काचित् गतिः क्रियते खलु। तादृशप्रकोष्ठः सः प्रघणः इति वा प्रघाणः इति वा उच्यते। तद् प्रपूर्वकात् हनधातोः एकत्र तत्र अजन्ततया अपरत्र घयन्ततया च अत्र निपातनं भवति। सम्यक्। हन इत्येतस्य घन इति आदेशः अपि अवगन्तुं शक्यः। णत्वं तु पूर्वदासंज्ञायामगः इत्यनेन सिद्धं भवति। परन्तु तत्र ग्रन्थकारः कथयति मूले पश्यन्तु, कर्मण्यप् नाम एषः कर्मणि अप् वर्तते, पक्षे वृद्धिः नाम उभयत्र अवेव वर्तते, घञ् नास्ति, वृद्धिः पाक्षिकी वर्तते इत्युच्यते। तर्हि अत्र घञः प्रसङ्गः यः मया उक्तः सः नास्ति, सः प्रमादेन उक्तः अवेव वर्तते इति। अस्तु इति अयम् एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना वयं पठामः। तत्र मूले व्याख्यायां च दृश्यते सूत्रम् उद्घनोत्याधानम् इति। सूत्रे उद्घनः इति एकं प्रथमान्तं पदं वर्तते, अत्याधानम् इत्यपि प्रथमान्तं पदं वर्तते। व्याख्याता कथयति अत्याधानं वाच्यं चेत्, वाच्येत्यत्र अनुस्वारः स्थापनीयः, अत्याधानं वाच्यं चेत् उत्पूर्वात् हन्तेरप् नाम उत्पूर्वकात् हनधातोः अप् इति प्रत्ययः भवति।
कथयति हस्य घत्वे उद्घन इति निपात्यते इत्यर्थः। हस्य घत्वे उद्घन इति नाम अप्रत्ययान्तः निपात्यते, निपातनमस्ति इदमपि। तत्र मूले कथयति अत्याधानम् उपरि स्थापनम्, एवं खलु। उपरि विद्यमाने देशविशेषे कस्यचित् वस्तुनः स्थापनम् अत्याधानम् इत्युच्यते, एवं खलु। अग्रे च कथयति मूले यस्मिन् कोष्ठे अन्यानि काष्ठानि स्थापयित्वा तक्ष्यन्ते तदुद्घनः, एवं खलु। करणे अधिकरणे अप् इति वर्तते। अपि च मूले उक्तः विषयः स्पष्टः खलु, यस्मिन् काष्ठे अन्यानि काष्ठानि स्थापयित्वा तक्ष्यन्ते, तेषां काचित् शिल्पक्रिया क्रियते अथवा विदार्यन्ते अथवा रूपविशेषः दीयते, तर्हि सः काष्ठविशेषः उद्घनः इत्युच्यते। अधिकरणे अप् प्रत्ययः अत्र भवति। सम्यक्। अयं विषयः स्पष्टः एव इति कृत्वा व्याख्या न कृता। सम्यक्। अग्रिमं सूत्रं पश्यामः। अपघनोऽङ्गम् इत्यस्ति। अपघनः इति प्रथमान्तं भवति, अङ्गम् इति अपि प्रथमान्तं भवति। व्याख्याता कथयति अङ्गं वाच्यं चेत् अपपूर्वात् हन्तेरप् हस्य घत्वे च अपघन इति निपात्यते इत्यर्थः। अपघन इति शब्दस्य अत्र निपातनं भवति। मूले किं कथयति अङ्गं शरीरावयवः। सम्यक्। सचेह न सर्वः किन्तु पाणिः पादश्च इत्याहुः। करणे अप् अपधातोऽन्यः, एवं खलु। अपधातु अपघातः इति पाणिः पादः इत्यादि अङ्गं किञ्चन विवक्षितं वर्तते यदि, तदा तस्मिन् अर्थे अपघनः इति शब्दः निपात्यते, एवं खलु। अपहन्यते अनेन इति, अतः एव करणे अपि इति उच्यमानमस्ति खलु। यत्र तु अङ्गार्थः नास्ति तत्र तु अपघातः, तत्र तु भावे घञ् तदेव तत्र तत्त्वं भवति, होहन्तिरणन्येषत्यनेन कुत्वं च भवति। हनस्थो चिण्णलोः इत्यनेन तत्त्वं, होहन्तिरणन्येषत्यनेन कुत्वम्, अतोपधायः इत्यनेन वृद्धिरपि द्रष्टव्या। अपघातः इति भवति। सम्यक्। ततः मूले किमुक्तं न च इह सर्वः किन्तु पाणिः पादश्च इत्याहुः। नाम पादः अथवा पाणिः एतद्वयमेव अपघनशब्दवाच्यतां भजते, नान्यानि अङ्गानि इति भावः। इति आहुः इति कथयन्ति के अभियुक्ताः विद्वांसः इति भावः। भाष्यादिषु स्याद्वा इति तु द्रष्टव्यम्। समीचीनम्। अग्रिमसूत्रं पश्यामः। करणे यो विदृषु इत्यस्ति। करणे इति तृतीयान्त क्षन्तव्यः सप्तम्यन्तं भवति। अयो विदृषु इति सप्तमी विभक्तेः बहुवचनान्तं भवति। अयश्च विश्च दृश्च अयो वि द्रवः तेषु अयो विदृषु। तत्र किं किम् अनुवर्तते इति चिन्तनीयमादौ। हनश्च वदः इत्यतः हनः इति, ततः अपघनोऽङ्गम् इत्यतः घनः इति एकदेशत्वेन स्वीकर्तुं शक्यते। अप् इति तु रुदोरप् इत्यतः अनुवर्तते एव। ततः अकृतिर्जकारकसंज्ञायाम् इति धातोः प्रत्ययः परश्च इति च अनुवर्तते। व्याख्याता सूत्रार्थं कथयति, मूलेपि उक्तं वर्तते, व्याख्यातारम् आदौ पश्यामः। अयस्
वि द्रु येषां द्वन्द्वः मूले तत्र उच्यते यत् एषु हन्तेः नाम एषु उपपदेषु सत्सु हन्तेः करणे अप् स्यात् घनादेशश्च इति इत्यस्ति। तत्र अयो हन्यते अनेन इति अयो घनः एवं खलु। तर्हि तदेव अयस् इति उपपदत्वात् हन धातोः प्रत्ययः तत्र भवति अप् इति तस्य तस्मिन् प्रत्यये परे धातोः घन इति आदेशः चापि भवति। अयस् इत्यत्र तु यः सकारः वर्तते तस्य सकारस्य रुत्वं भवति, तस्य उत्वं भवति, अयो इति जायते, अयो घनः इति च सिद्ध्यति। ततः वि इति उपपदे विघनः, द्रु इति उपपदे द्रुघनः, द्रुघणः इत्येके इति केचन कथयन्ति। नाम पूर्वदासंज्ञायामिति णत्वं भवति इति केचन कथयन्ति। संज्ञैषा कुठारस्य खलु। अतः पूर्वपदात् संज्ञायां तत्र संज्ञायां गम्यमानं णत्वं स्यात् इति भावः। परन्तु द्रुघनः इत्यपि उच्यमानं वर्तते। तथा चेत् णत्वं कथं वार्येत? व्याख्याता कथयति द्रुघन इति असंज्ञात्वात् पूर्वदात् संज्ञायाम् इति णत्वम् इति भावः। संज्ञात्वमते आह द्रुघण इति, तत्र तु द्रुघण इत्युच्यते। संज्ञात्वम् अस्य असंज्ञात्वम् इति उभयथापि मतभेदः वर्तते इति भावः। तथा द्रुर्वृक्षः इत्युच्यते। नाम द्रु इति उपपदत्वेन अत्र यः स्वीकृतः तस्य कः अर्थः? वृक्षः। द्रुधातोः क्विप् इति प्रत्ययः क्रियते चेत् वृक्षार्थः लभ्यते इति भावः। एवं खलु इति अयमत्र भवति विशेषः सूत्रे। अधुना अग्रिमं सूत्रं पठामः, येन अप् इति प्रत्ययः अपि विधीयते, क इति प्रत्ययः अपि विधीयते। मूले व्याख्यायां च सूत्रं दृश्यते। स्तम्भे कचा इति। तत्र स्तम्भे इति सप्तम्यन्तं भवति, क इति लुप्तप्रथमाकं भवति। व्याख्याता अपि कथयन्नस्ति केति लुप्तप्रथमाकं, च इति अव्ययपदं भवति। तत्र कर्णयो विदृशु इत्यतः कर्णे इति हनश्च पदः इत्यतः हनः इति, घनः इति अपघनोऽङ्गम् इत्यतः घन इति एकदेशत्वेन, किञ्च हनः किञ्च अप् इति च अनुवर्तते। धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। तत्र सूत्रार्थः उच्यते। मूलं पश्यामः चेत् स्तम्भ स्तम्भे उपपदे हन्तेः करणे कः स्यात् अप् च। कप्रत्ययो भवति अप् इत्यपि भवति। पक्षे घनादेशश्च व्याख्याता कथयति अप् च पक्षे इति अप्सम्बद्धस्य एव घनादेशस्य अनुवृत्तेरिति भावः इत्यस्ति। तर्हि घनादेशः पक्षे इत्युक्तं खलु। पक्षे घनादेशश्च, घनादेशः पाक्षिकः वर्तते इति भावः। नाम अपप्रत्ययपक्षे तत्र घनादेशः, कप्रत्ययपक्षे तु घनादेशः न इति भावः। अतः कप्रत्ययान्ततया उदाहरणं प्रस्तूयमानं वर्तते। स्तम्भघ्नः इति। स्तम्भं हन्ति इति विग्रहे सति व्याख्याता कथयति स्तम्भघ्न इति कप्रत्यये गमहन इति उपधा लोपः। एवं खलु। गमहनजनखनकसान् लोपः इत्यनेन उपधा लोपः भवति। एवं खलु। तर्हि स्तम्भ हन् का इत्यस्य अ अवशिष्यते। स्तम्भ ह न आ होहन्ते नन्नेषु हकारस्य घकारः स्तम्भघ्न स्तम्भघ्न इति सिद्ध्यति।
स्तम्भः हन्यते, परन्तु करणे एव खलु, तर्हि स्तम्भः हन्यते अनेन इत्येव विग्रहः युज्यते। स्तम्भं हन्ति इति तु विग्रहः न युज्यते। पक्षे नाम अपः पक्षे स्तम्भघनः, हन इत्येतस्य स्थाने घन इति आदेशः भवति इति इत्यस्ति। ततः अग्रे कथ्यते करणे इत्येव स्तम्भघातः, नाम करणार्थः यदि न भवति तदा तु स्तम्भघातः इत्येव भवति। कथयति घञ् चजोः कुघिण्यतोः इत्यनेन कुत्वं भवति, उपधः वृद्धिश्चापि भवति, अत उपधायाः इत्यनेन, अतः स्तम्भघातः इत्यपि सिद्ध्यति इति भावः। एवं खलु स्तम्भघ्नः स्तम्भघनः इति यद् उदाहरणद्वयं साधितं तदेव येन तृणादीनां कर्तनं क्रियते तादृश लुनात्रविशेषः इति अयं विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना वयं पठामः। मूले व्याख्यायाञ्च अग्रे सूत्रं दृश्यते, परौघः इति। तत्र परौ इति पञ्चम्यन्तं भवति, क्षन्तव्यः सप्तमी विभक्तेः एकवचनान्तं भवति, घः इति प्रथमान्तं भवति। सम्यक् प्रकृते कर्णयो विदृशु इत्यतः कर्णे इति, हनश्च वदः इत्यतः हनः इति, रुदोरप् इत्यतः अप् इति धातोः प्रत्ययः परश्च, एते च अधिकाराः अत्र लभ्यन्ते। तत्र मूले सूत्रार्थः उच्यमानः अस्ति, परौ हन्तेः अप् स्यात् कर्णे घशब्दश्चादेशः इति इत्यस्ति। तत्र कर्णे हनः इति अविति च अनुवर्तते, तद् उक्तमेव अस्तु। तदाह परौ हन्तेरिति। सम्यक्, तर्हि उदाहरणं पश्यामः, सूत्रार्थः स्पष्टः एव अस्ति। परिहन्यते अनेन इति परिघः, तदेव शस्त्रविशेषः एव वर्तते इति अस्ति। नाम लौहस्य गदाविशेषः परिघ इत्युच्यते। तर्हि परि इति एतस्मात् पूर्वात् हन् धातुः भवति, अप् प्रत्ययः भवति, धातोः घ इति आदेशः भवति, घशब्दादेशः नाम घकाराकारसङ्घातरूपः आदेशः भवति। अपि परतः पररूपं वक्तव्यं, परिघः इति सिद्ध्यति न वा इति भवति अत्र उदाहरणं। ततः अग्रिमं सूत्रं पश्यामः। मूले व्याख्यायाञ्च सूत्रं दृश्यते, परेश्च घङ्कयोः इत्यस्ति। तत्र परेः इति पञ्चम्यन्तं भवति, च इति अव्ययपदं भवति, घाङ्कयोः इति सप्तमी विभक्तेः द्विवचनान्तं भवति, घश्च अङ्कश्च घाङ्कौ तयोः घाङ्कयोः। अस्तु, मूले सूत्रार्थः उच्यते, व्याख्याता इङ्गितं करोति, रेफस्य लोभे इति। मूले पश्यन्तु, रेफस्य परेः रेफस्य लो वा स्यात् घशब्दे अङ्कशब्दे च। इदं सूत्रम् आष्टमिकं वर्तते। कृपोरोलः इत्यतः रहलः इति अनुवर्तते, अचिविभाषा इत्यतः विभाषा इति च अनुवर्तते। तदेव व्याख्याता कथयन् अस्ति, कृपोरोलः इत्यतः रोल इति, अचिविभाषा इत्यतः विभाषेति च अनुवर्तते इति भावः इत्युच्यते। ततः परिघः पलिघः परिघः इति रूपद्वयं सिद्धं भवति। घप्रत्ययः परिघशब्दः पूर्वं साधितः एव खलु, एवं खलु, परौघः इत्यनेन।
तत्र परि इत्येतस्मात् परतः घ इति शब्दः अस्ति एव, अतः रेफः यः अस्ति तस्य लत्वं विकल्पेन भवति। पलिघः परिघः इति सिद्ध्यति। ततः व्याख्याविचारं पश्चात् पश्यामः। मूले रूपान्तरमपि पश्यामः। पर्यङ्कः पल्यङ्कः इति उदाहरणद्वयमस्ति। परि इति शब्दात् परतः अङ्क इति शब्दः यदि भवति तदापि परि इत्येतस्य रेफस्य लत्वं भवति। अतः लत्वपक्षे पल्यङ्कः, लत्वाभावपक्षे पर्यङ्कः इति भवति। एवं खलु इति विशेषः। अग्रे अत्र विशेषः उच्यमानः वर्तते। व्याख्यातारमादौ पश्यामः, ततः मूलं प्रति आगच्छामः। उच्यते कृपोरोलः इत्यतः रोल इति नैव ननु ननु इत्यतः ननु कृत्रिमयोः कृत्रिमे कार्यसम्प्रत्ययः इति न्यायात् इह घसंज्ञकयोः तमपोरेव ग्रहणं स्यात्। एवं खलु घ इति कृत्रिमत्वं भजते। एवं खलु प्रकृते विद्यमानः यः घ इति तस्य तु कृत्रिमत्वं नास्ति। वा न वा? परेश्च घाङ्कयो घ इति परतः भवेत्, तदा लत्वं भवति इति। एवं खलु। अपि च हनद् इत्येतस्य यद्यपि घ इति आदेशः कृतः वर्तते, न वा? केन? परौघः इत्यनेन। परन्तु तस्य कृत्रिमत्वं नास्ति, तस्य अकृत्रिमत्वमेव वर्तते। कृत्रिमत्वं प्रकृते कृत्रिमत्वं भवति तर्प्तमपौ घः, नाम तर्पः तमपः च घ इति नाम यद्विहितं वर्तते तस्य कृत्रिमत्वं वर्तते। तर्हि तमपोः एव ग्रहणं स्यात् क्व? परेश्च घाङ्कयोः इत्यनेन घ इत्यनेन। तथा चेत् पलिघः परिघः इत्यत्र यः घ अस्ति सः तु घ, तत्र तु तर्वा तमप्वा नास्ति खलु। यथा तरत्तमपौ घ इत्यनेन तथा उच्यते। अतः तयोरेव ग्रहणं स्यात्, अत्र न स्यात् यदि तर्हि लत्वं न स्यात् पलिघ इत्यत्र। कथयति न तु घशब्दस्य। कुतः कथयति? स्वरूपं शब्दस्य इत्यत्र अशब्दसंज्ञा इति पर्युदासाच्च इत्यतः आह। अपरञ्च स्वरूपं शब्दस्य शब्दसंज्ञा शब्दस्य स्वरूपं गृह्यते, परन्तु शब्दशास्त्रे या संज्ञा तां विना। एवं खलु। अतः शब्दशास्त्रे घ इति संज्ञा वर्तते, अतः तर्प्वा तमप्वा इति ग्राह्यं। घ इत्येतस्य स्वरूपं तु न गृहीतुं शक्यते। इत्यतः इहेति मूले पश्यतु। इह तरप्तमपौ घः इति कृत्रिमस्य न ग्रहणं। कुतः? व्याख्यानात्। एवं खलु। व्याख्यानं नाम व्याख्यानतो विशेषप्रतिपत्तिः न हि सन्देहादलक्षणम् इति। मानवः नाम प्रकृते कृत्रिमस्य घ इति तरप्तमपौ घः इति कृत्रिमः यः घ वर्तते तस्य ग्रहणं नास्ति। प्रकृते तु घ इति यः शब्दः वर्तते स एव गृह्यते इति व्याख्यानात्, नाम भाष्यादिग्रन्थस्य व्याख्यानं सम्यक् दृष्ट्वा आलोच्य स्वयमपि तत्र व्याख्यानं विधाय एवं निर्णयः स्वीकर्तव्यः भवति इति भावः। एवं खलु इत्यस्ति। ततः अग्रे पश्यामः। अग्रे सूत्रं वर्तते उपघ्न आश्रये इति। तत्र उपघ्नः इति प्रथमाविभक्तेः एकवचनान्तं भवति। आश्रये इति सप्तमीविभक्तेः एकवचनान्तं भवति। सम्यक्। प्रकृतेपि उपघ्न इति शब्दः निपात्यते। तत्र
उप इति शब्दः उपपदत्वेन भवति यदा तदा हनधातोः करणे अप्रत्ययः अपि च धातोः उपधायाः लोपः अपि निपात्यते अत्र तदेव च मूले उच्यमानमस्ति उपपूर्वात् हन्ते रप् स्यात् उपधः लोपश्च आश्रयशब्देन सामीप्यं लक्ष्यते इत्युच्यते अस्तु ततः पूर्वं व्याख्यातः किं कथयति पश्यामः उपघ्न आश्रये गम्ये उपघ्न इति निपात्यते इत्यर्थः फलितमाह उपपूर्वादिति लक्ष्यते इति व्याख्यानादिति भावः व्याख्यानात् एवं रीत्या आश्रयशब्देन सामीप्यार्थः अत्र ग्राह्यः इति भावः ततः अग्रे उदाहरणं कथयति पर्वतेन उपहन्यन्ते सामीप्येन गम्यते पर्वतेन उपहन्यते सामीप्येन गम्यते इति पर्वतोपघ्नः एवं खलु अतः उपघ्न इति सामीप्येन गम्यते सामीप्येन गमनक्रिया सा उपघ्न इति पदवाच्या भवति इति भावः एवं खलु पर्वतस्य समीपेन गमनं क्रियते आश्रयशब्देन सामीप्यम् इत्युक्तं खलु तत्र यस्य आश्रयं स्वीकृत्य पर्वतस्य सामीप्येन गम्यते सः पर्वतोघ्नः इति तत्र अर्थः अत्र वस्तुतः ग्राह्यः पर्वतेन साक्षात् उक्तं खलु पर्वतेन उपहन्यते सामीप्येन गम्यते इति पर्वतोपघ्नः भवति सामीप्येन गमनं यमाश्रित्य भवति सः पर्वतोपघ्नः भवति इति भावः इति अयमत्र भवति विशेषः अग्रिमं सूत्रमधुना पठामः सङ्घोद्घौ गणप्रशंसयोः इति सङ्घोद्घौ इति प्रथमाविभक्तेः द्विवचनान्तं भवति गणप्रशंसयोः इति सप्तमीविभक्तेः द्विवचनान्तं भवति तत्र सङ्घश्च उद्घश्च सङ्घोद्घौ इति इतरेतरयोगद्वन्द्वः गणश्च प्रशंसा च गणप्रशंसे तयोः गणप्रशंसयोः इत्यत्रापि इतरेतरयोगद्वन्द्वः एव तत्र व्याख्याता कथयति यथासङ्ख्यमन्वयः गणे सङ्घः इति प्रशंसायाम् उद्घ इति च निपात्यते इत्यर्थः सम्यक् सम् उत् अनयोः उपपदयोः व्याख्यातारमेव पश्यन्तु सम् उत् अनयोः उपपदयोः हन्ते रप्रत्ययः तिलोपं घत्वं च निपात्यते इति यावत् संहननं सङ्घः सङ्घ इति शब्दे उच्यमानं वर्तते सम् अपि च उद्घ इत्यत्र उत् इति भवति उपसर्गः अथवा उपपदभूतः शब्दः अनयोः उपपदयोः हनधातुः उभयत्र समानः अस्ति अपप्रत्ययः उभयत्र समानः वर्तते टिलोपः उभयत्र समानः वर्तते घत्वमपि उभयत्र समानं वर्तते प्रत्ययभेदः वर्तते तावदेव एतेषां सर्वेषामपि निपातनं क्रियते सङ्घः उद्घः इति रूपद्वयं सिद्धं भवति व्याख्याता अग्रे इङ्गितं करोति संहननमिति मूले पश्यन्तु संहननं सङ्घः इति खलु उच्यते मेलनमित्यर्थः भावे उपसर्गवशात् एतादृशः अर्थः अत्र लभ्यते इति भावः नाम एवं खलु अग्रे उद्धन्यते उत्कृष्टः ज्ञायते इति उद्घः उद्घशब्दस्य अयम् अर्थः भवति अत्र कर्मणि अपवर्तते सङ्घः इत्यत्र भावे अपवर्तते
उद्घ इत्यत्र कर्मण्यप वर्तते इति भावः। गत्यर्थानाम् इति व्याख्याता इङ्गितं करोति। मूले पश्यामः। गत्यर्थानां बुद्ध्यर्थत्वात् हन्तिर्ज्ञाने। गत्यर्थाः बुद्ध्यर्थकत्वं भजन्ते, अतः अत्र हन् धातुः ज्ञानार्थकः वर्तते, न तु हननार्थकः इति भावः। व्याख्याता सर्वे गत्यर्थाः ज्ञानार्थाः इति न्यायादिति भावः। इति न्यायः भाष्यादौ क्वचिदुक्तः यः तं न्यायसिद्धान्तं पुरस्कृत्य अत्रापि वयं हनधातोः बुद्ध्यर्थकत्वं स्वीकुर्मः इति भावः। सम्यक्। इति अयम् एतावान् विशेषः सङ्घोद्घौगणप्रशंसयोः इति सूत्रगतः भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। व्याख्याता इङ्गितं करोति। निघो मूलं पश्यामश्चेत् निघो निमित्तम् इत्यस्ति। तत्र निघः इति प्रथमान्तं भवति, निमित्तम् इत्यपि प्रथमान्तमेव भवति। वानवः तत्र व्याख्याता कथयति निमित्तं वाच्यं चेत् निघ इति शब्दः निपात्यते। इहापि अप् नाम हनधातोः तिलोपः घत्वं च निपात्यते इत्यर्थः। निमित्तशब्दं व्याचिष्टे नाम निमित्तशब्दस्य तर्हि कोऽर्थः? समन्तान्मितं निमित्तं समन्तान्मितं निमित्तमिति अग्रे कथयति व्याख्याता। निः समन्तादित्यर्थः। अव्ययानाम् अनेकार्थत्वात् इति भावः। अव्ययानामपि अनेकार्थत्वं भवति भोः इति। निर्विशेषमिति मूले पश्यन्तु। निर्विशेषं हन्यन्ते ज्ञायन्ते इति निघाः वृक्षाः खलु। तर्हि प्रकृते वृक्षार्थे नाम निमित्तपदवाच्यः वृक्षः कश्चन भवति, तस्मिन् अर्थे अयं प्रयोगः क्रियमाणः वर्तते इति भावः। एवं खलु। निर्विशेषं हन्यन्ते ज्ञायन्ते, हन्यन्ते इत्यस्य कोऽर्थः? ज्ञायन्ते इति अर्थः। इति निघाः। सम्यक्। तर्हि पश्यन्तु, हनधातोः एकमेव अर्थम् उक्त्वा सर्वत्र समन्वयनं कर्तुं न शक्यते। गत्यर्थकत्वात् ज्ञानार्थकत्वमपि वर्तते। एवं खलु। अतः गोघ्न इत्यस्य अयमपि अर्थः कर्तुं शक्यते। गां सम्यक्तया जानाति यः, अवगच्छति यः, सः गोघ्नः इत्यपि खलु भवितुमर्हति इत्यस्ति विशेषः। तत्सर्वं व्याकरणं पठित्वैव ज्ञायते भोः। अग्रे कथयति नाम एतदुक्तं खलु मूले किं निर्विशेषं हन्यन्ते ज्ञायन्ते इति निघाः वृक्षाः समारोहणपरिणाः इत्यर्थः। व्याख्याता कथयति इह नि इति अव्ययं निर्विशेषे हन्तिर्ज्ञानार्थे इति भावः। समेति नाम समारोहणपरिणाः इत्यर्थः। कथयति समौ आरोहपरिणाहौ औन्नत्यस्थौल्ये येषाम् इति विग्रहः। नाम आरोहः नाम औन्नत्यं, परिणाहः नाम स्थौल्यं। ते एते वृक्षाः भवन्ति इति भावः। अतः निघशब्दद्वारा तेषाम् एवं रीत्या अर्थः अवगन्तव्यः। अतः अत्र तादृशः दुष्टः अर्थः न ग्राह्यः। येषां नाम यस्य हननं क्रियते स एव वृक्षः, यस्य कर्तनं क्रियते स एव वृक्षः न। एवं विशिष्टार्थः वृक्षार्थे प्रयुज्यमाने निघ इति शब्दे भवति इति भावः। निमित्तम् इत्यस्य अर्थः दृष्टः एव। समन्तान्निमित्तं निमित्तम् इति। ततः एतत् सूत्रगतः विशेषः सम्पन्नः। अधुना वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं भवति द्वितः त्रिः इति। द्वितः इति पञ्चमी विभक्तेः एकवचनान्तं भवति।
क्त्रिः इति प्रथमान्तं प्रथमाविभक्तेः एकवचनान्तं भवति। तत्र भावे इत्येतस्य अनुवर्तनं भवति। अकर्तरिचकारके इति तु प्रायः न स्यात्। पश्यामः, धातोः प्रत्ययः परश्च एतत्तु लभ्यते एव। व्याख्याता द्वितः इत्येतस्य विग्रहं कथयति। डुः इत्यस्य सः द्वित्, तस्मात् क्त्रिप्रत्ययः इत्यर्थः। ककारः त्रि इति अवशिष्यते। अयं भावे एवेति सत्यं सत्यं मूले उच्यते। अयं भावे एव इति स्वभावात्। एवं खलु, अत्र भावे इत्येव अनुवर्तते, न तु अकर्तरिचकारके इत्यपीति भावः, तद् न भवति। कुतः? स्वभावात् कथयति। पाकादिना निवृत्तम् इत्यर्थे पक्त्रिमम् इत्यादौ त्रिप्रत्ययान्तानां पाकादिष्वेव लोके प्रयोगदर्शनादिति भावः। नाम लक्ष्यानुरोधः, नाम त्रिप्रत्ययान्ताः भावातिरिक्तार्थे न दृश्यन्ते इति अभिप्रायः। एवं खलु इत्यस्ति। ततः पूर्वं पठितं सूत्रमत्र स्मार्यमाणं वर्तते। तत्र लक्ष्यम् अस्माकं पक्त्रिमम् उप्त्रिमम् इति वर्तते। अतः तदर्थम् अग्रे यानि सूत्राणि, नाम पूर्वं ये विचाराः पठिताः तान् अत्र कथयन्नस्ति, स्मारयन्नस्ति। तत्र आदौ तु त्रेर्मं नित्यम् इत्यस्ति। चतुर्थपादे इदं सूत्रं, नाम चतुर्थाध्यायस्य चतुर्थे पादे इदं सूत्रं भवति। मप् नित्यम् इति छेदः। एवं खलु। तत्र तद्धितेषु अस्माभिः पठितं स्यात्, भवन्तः स्मरेयुः। त्रिप्रत्ययान्तप्रकृतिकात् तृतीयान्तात् निवृत्ते अर्थे मप् स्यात् नित्यं कृत्या निवृत्तं कृत्रिमम् इति पठितमासीत् खलु। अस्तु, अत्र किम् उच्यमानमस्ति पश्यामः। मप् नित्यमिति छेदः। निवृत्ते इति मूले पश्यामः किमुक्तं। त्रिप्रत्ययान्तान् मप् निवृत्ते अर्थे, तस्य सूत्रार्थः स्मार्यमाणः वर्तते। कथयति। निर्वृत्तेक्षद्यूतादिभ्यः इत्यतस्तदनुवृत्तेरिति भावः। तद्धितप्रकरणे व्याख्यातमप्येतत् इह स्मरणाय पुनर्व्याख्यातं। नन्विह नित्यग्रहणं व्यर्थं क्व तेर्मम नित्यम् इत्यत्र। एवं खलु। अतः अयं यः विशिष्टः विचारः क्रियमाणः अस्ति तम् एकवारं शृणुमः। नन्विह नित्यग्रहणं व्यर्थं न च समर्थानां प्रथमाद्वा इति महाविभाषानिवृत्त्यर्थं तदिति वाच्यम्। अत्र हि निवृत्तग्रहणम् अनुवर्तते, निर्वृत्तग्रहणम् अनुवर्तते। तथा च निर्वृत्तार्थविवक्षायां त्रिप्रत्ययान्तात् मप् प्रत्ययस्य नित्यतया पक्त्र्यादिना निवृत्तम् इति वाक्यनिवृत्तावपि पाकः अस्य अस्तीत्यादिवत् पक्त्रिः अस्ति भविष्यतीत्यादि प्रसज्येत, तच्च अनिष्टम्। त्रिप्रत्ययान्तस्य निवृत्तार्थ अविवक्षायामपि सर्वदा मप्रत्यये शिरस्कतायाः एव इष्टत्वात्। एवं खलु। इत्यतः आह नित्यग्रहणात् इति मूले पश्यन्तु। नित्यग्रहणात् तिर्मब्विषयः। क्तिर्प्रत्ययः क्त्रि इति प्रत्ययः मब्विषयः, नाम क्त्रिप्रत्ययात् मप्रत्ययः भवत्येव न भवति इति नास्ति। त्रिप्रत्ययान्तात् मप्रत्ययः विधेय एव इति कथयति। न हि महाविभाषा निवृत्त्यर्थं नित्यग्रहणं निर्वृत्तेक्षद्यूतादिभ्यः त्रेस्तु मप् इत्येकसूत्रत्वेन एव सिद्धे पृथक् योगकरणादेव महाभाषा निवृत्तिसिद्धेः। तथा च नित्यग्रहणसामर्थ्यात् नित्यमिति योगान्तरं विज्ञायते। तथा च निर्वृत्तेति निवृत्तं। तथा च
क्तिप्रत्ययान्तः निवृत्तार्थयोगे तदयोगे च सर्वदा मप्रत्ययान्त एव स्यादिति लभ्यते। एवञ्च क्तिप्रत्ययः मप्रत्ययं विना न केवलः क्वापि न प्रयुज्यते इति लभ्यते इत्यर्थः। एतच्च भाष्ये स्पष्टं। सम्यक्। तर्हि मित्राणि, एतावता विवेचनेन प्रकृते किं ज्ञायते, कः सिद्धान्तः ज्ञायते, स्वतन्त्रस्य क्तिप्रत्ययस्य क्तिप्रत्ययान्तस्य वा तत्र प्रयोगः न सुतरां वर्तते। मप्रत्ययान्ततैव प्रयोगः क्तिप्रत्ययस्य भवति इति भावः। सम्यक्। तदेतं विषयं वयं बुद्धौ स्थापयेम। सम्यक्। अस्तु। तर्हि अग्रे किमस्ति? अत एवेति मूले पश्यन्तु। अतएव त्र्यन्त्येन न विग्रहः। कथयति व्याख्या? क्तिप्रत्ययस्य मपप्रत्ययं विना प्रयोगाभावात् पक्त्र्या निर्वृत्तमिति स्वपदविग्रहो नास्ति, किन्तु पाकेन निर्वृत्तमिति अस्वपदविग्रहः इत्यर्थः। सम्यक्। यः च मूले दृष्टः एव अस्ति। नाम क्तिप्रत्ययान्तस्य प्रयोगः एव नास्ति, तर्हि क्तिप्रत्ययान्ततया विग्रहोऽपि न सम्भवति। पाकेन निर्वृत्तं पक्त्रिमं। तर्हि पच धातोः क्तिप्रत्ययः द्वितः क्त्रिः इत्यनेन पच क्त्रि चोः कुः इति कुत्वम्। एवं खलु? पक् त्रि पक्त्रि इति जातं। क्तेर्मनित्यमित्यनेन नित्यतया मप प्रत्यय पक्त्रिम विभक्तिकार्ये कृते पक्त्रिमम् इति सिद्ध्यति। पाकेन निर्वृत्तं पक्त्रिमम्। समीचीनं। निर्वृत्तम् इत्यर्थस्तु तदेव। क्तेर्मम नित्यमित्यत्र उक्तमेव। क्तिप्रत्ययान्तान् मप् निवृत्तेऽर्थे स च नित्यतया भवति। पाकेन उत्पन्नम् अथवा सिद्धं यद् वर्तते तत् पक्त्रिमम् इति भवति। कृत्रिमम् इत्यादिषु कृत्रिमयोः तत्र कृत्रिमयोः कृत्रिमस्यैव ग्रहणम् इत्यादिषु कृत्रिम इति शब्दः खलु पठ्यते। तत्रापि एवमेव द्रष्टव्यं। करणेन निवृत्तं, तत्र ल्युट् भावे वक्तव्यः कश्चन, अतः करणेन निवृत्तम् इति कृत्रिमम् इति किमपि वक्तव्यम्। एवं क्तिप्रत्ययः अस्तु अग्रे कथयति। अतएवेति क्तिप्रत्ययस्य मप्रत्ययं विना प्रयोगाभावात् पक्त्र्या। अस्तु, एतदपि पठितम्। उपत्रिमम् इति पठामः। कित्वात् वचिस्वपि यजादीनां किति इति सम्प्रसारणमिति भावः। तत्र डुवप् इति धातुः भवति खलु, सः द्वित् वर्तते, अतः वपधातुः क्त्रि वप्त्रि। ततः तत्र वस्तु वापेन निवृत्तम् इति विग्रहः तत्र कर्तव्यः। वप्त्रि अस्वपदविग्रहः एव, अतः वप् त्रि क्त्रि प्रत्ययान्तात् क्तेर्मं नित्यम् इत्यनेन मप् प्रत्ययः उपत्रिमम् इति सिद्ध्यति। तर्हि एते विशेषाः अत्र वर्तन्ते। डुवप् इति धातोः निर्देशः मूले साक्षात् स्वयमेव ग्रन्थकारेण कृतः एव वर्तते, नाम द्वित् वर्तते अयं धातुः इति एतत् सूचनाय। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अधुना अग्रिमं सूत्रं वयं पठामः। त्वितोऽथुच् इत्यस्ति। अथुजिति शेषः, अनैव अथुजिति छेदः इति कथयति। ट्वितः अथुच्, ट्वितः इति पञ्चम्यन्तम्, अथुच् इति प्रथमान्तम्। अथुचः चकारस्य इति संज्ञा भवति, अतु इति अवशिष्यते। व्याख्याता ट्वित् इति एतस्य विग्रहं कथयति। टु इति यस्य इति विग्रहः। एवं तत्र व्याख्याता कथयति। टु ओष्वी गतिवृद्ध्योः इत्यस्य रूपं। नैव ततः पूर्वं किं वदति? अथुजिति शेषः टु इति यस्य विग्रहः श्वयथुः। अस्तु।
ततः पूर्वम् अन्यदपि अस्ति खलु मूले किं कथयति अयमपि स्वभावात् भावे एव नाम प्रयोगवशात् लोके भावे एव प्रयोगाः अत्र दृश्यन्ते इति कृत्वा सम्यक्। अतः प्रकृते टु वेप् टित् वर्तते धातु वेप् इति अवशिष्यते अथु वेपथुः कम्पनार्थे प्रयुज्यते खलु शब्दः एवं खलु। ततः टु ओष्वि गतिवृद्धिः इत्यस्य रूपं किं श्वयथुः तर्हि श्वि अथुच् श्वि अथु धातोः गुणः अयादेशः श्वय अथु श्वयथु इति सिद्ध्यति एवं खलु। कोऽर्थः श्वयथुः इत्येतस्य इति चेत् क्षुतम् आयाति खलु आच्छि इति अथवा क्षवतुः वासः इति श्वयथुः इति शोभो वा इति द्रष्टव्यं कोशः सकृतं मृग्यः किञ्चित् मम अर्थगतः भ्रमः जायमानः वर्तते प्रायः शोभः इत्येव स्यात् शोथः एवमेव शरीरे ताडनाद्याघातेन कदाचित् मांसवृद्धिविशेषः वेदनया जायते खलु सः शोथ इति शोभ इत्यपि उच्यते इत्यपि स्मरन्नस्मि द्रष्टव्यम् अस्तु इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रे अग्रिमसूत्रं प्रति इङ्गितं करोति व्याख्याता यजया च सूत्रं श्चुत्वप्रकरणे सन्धौ अस्माभिः श्रुतपूर्वमिदं पठ्यते तु अधुना। मूले सूत्रं भवति यजया च यतविच्छप्रच्छरक्षोणम् इति व्याख्याता कथयति अकर्तरिचकारके भावे इति चानुवर्तते धातोः प्रत्ययः परस्य इत्यादिकमपि सर्वं लभ्यते सम्यक्। तत्र यजया च यतविच्छप्रच्छरक्षः इति पञ्चम्यन्तं समाहारद्वन्द्वः भवति पञ्चमी विभक्तेः एकवचनान्तं भवति नङ् इति प्रथमान्तं भवति उदाह्रियते नाम सूत्रार्थः कः यजादिभ्यः नङ् इति प्रत्ययः भवति इति भावे कर्तृचकारके इति भावः। यज्ञः यज् धातोः नङ् न इत्येतस्य श्चुत्वेन ञकारः जज्ञोः ज्ञ इति जायते अतः यज्ञः इति तत्र भवति रूपं सिद्धं सम्यक्। याच्ञ या च धातुः वर्तते ततः नङ् भवति श्चुत्वेन नकारस्य ञकारः याच्ञ याच्ञ अदन्तलक्षणेटापि याच्ञ नस्य श्चुत्वेन ञः इति व्याख्यात्रा उक्तम् अस्तु। ततः यत्नः यति प्रयत्न इति धातुः यत् इति धातुः अस्ति खलु अग्रिमः ततः नङि यत्न यत्न विष्ण तर्हि तत्र विच्छ इति धातुः भवति खलु विच्छप्रच्छरक्षोणं तर्हि विच्छ न तदेव व्याख्यातः विच्छेर्णं छोः इति शः छोः षूडनुनासीतेन षत्वं भवति षत्वे च सति तुक् अपसरति निमित्तापाय नैमित्तिकस्याप्यपाय अपायः इति कारणं तर्हि विष्ण विष्ण श्चुत्वं तु न भवति शात् इति निषेधः पूर्वनिषेधः पठितः अस्ति खलु कथयति एवं प्रच्छेर्णङि रूपम् एवं खलु। अतः तत्र प्रच्छ न अत्रापि तदेव छोषूडनुनासिकजत्यनेन तत्र षत्वं भवति प्रश्न प्रश्न व्याख्याता कथयति ग्रहिज्या इति सम्प्रसारणमाशङ्क्याः प्रश्ने चेति मूले पश्यन्तु प्रश्ने चासन्नकाले इति ज्ञापकान्न सम्प्रसारणं न भवति। अग्रे कथयति ननु सम्प्रसारणभावे ङित्वं व्यर्थम् इत्यतः आह कस्य नङ् इत्येतस्य ङित्वं इति कथयति ङित्वं तु विष्णु इत्यत्र गुणनिषेधः नाम विष्णु इत्यत्र गुणः न प्रवर्तेत तदर्थं ङित्करणं प्रत्ययस्य कृतं वर्तते। रक्षणः रक्षधातोः न भवति रषाभ्यां नोनस्मानवदित्यत्वं भवति रक्षणः इति रूपं सिद्धं भवति रक्षणं रक्षणः
इमानि रूपाणि अत्र भवन्ति, एते च विशेषाः अत्र भवन्ति। अग्रिमं सूत्रमादाय अग्रिमे पाठे उपस्थिताः भवामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिः हृदिवम् तोष्टुयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च उत्तरकृदन्तप्रकरणस्यास्य अस्माकं क्रमे एषः तत्र दशमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।